योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। श्री गुरुभ्यो नमः। अथ पातंजलि योग सूत्राणि मूलपाठः। समाधिपादः प्रथमः। अथ योगानुशासनम्। योगश्चित्तवृत्तिनिरोधः। तदा द्रष्टुः स्वरूपेऽवस्थानम् वृत्तिसारूप्यमितरत्र। वृत्तयः पञ्चतयः क्लिष्टा अक्लिष्टाः प्रमाणविपर्ययविकल्प निद्रास्मृतयः प्रत्यक्षानुमानागमाः प्रमाणानि विपर्ययो मिथ्याज्ञानम् अतद्रूपप्रतिष्ठम् शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः अभावप्रत्ययालम्बना वृत्तिर्निद्रा अनुभूतविषया सम्प्रमोषः स्मृतिः अभ्यासवैराग्याभ्यां तन्निरोधः तत्र स्थितौ यत्नोऽभ्यासः स तु दीर्घकालनिरन्तर्यसत्कार सेवितो दृढभूमिः दृष्टानुश्रविकविषयवितृष्णस्य वशीकारसंज्ञा वैराग्यम् तत्परम् पुरुषख्यातेर्गुणवैतृष्ण्यम् वितर्कविचारानन्दास्मिता रूपानुगमात् सम्प्रज्ञातः विरामप्रत्ययाभ्यासपूर्वः संस्कारशेषोऽन्यः भवप्रत्ययो विदेहप्रकृतिलयानाम् श्रद्धा वीर्यस्मृति समाधि प्रज्ञापूर्वक इतरेषाम् तीव्रसंवेगानाम् आसन्नः मृदुमध्याधिमात्रत्वात् ततोऽपि विशेषः ईश्वरप्रणिधानाद्वा क्लेशकर्मविपाकाशयैर् परामृष्टः पुरुषविशेष ईश्वरः तत्र निरतिशयं सर्वज्ञबीजम् स एषः पूर्वेषामपि गुरुः कालेनानवच्छेदात् तस्य वाचकः प्रणवः तज्जपस्तदर्थभावनम् ततः प्रत्यक्चेतनाधिगमोऽप्यन्तरायाभावश्च व्याधिस्त्यानसंशयप्रमादा लस्याव्रतिभ्रान्तिदर्शना लब्धभूमिकत्वा नवस्थितत्वानि चित्तविक्षेपास्ते अन्तरायाः दुःखदौर्मनस्य अङ्गमे जयत्व श्वासप्रश्वासाविक्षेपसह भुवः तत्प्रतिषेधार्थमेकतत्त्वाभ्यासः मैत्रीकरुणामुदितोपेक्षाणां सुखदुःखपुण्यापुण्यविषयाणां भावनातश्चित्तप्रसादनम् प्रच्छर्दनविधारणाभ्यां वा प्राणस्य
विषयवती वा प्रवृत्तिरुत्पन्ना मनसः स्थितिनिबन्धनी विशोका वा ज्योतिष्मती वीतरागविषयं वा चित्तम् स्वप्ननिद्राज्ञानालम्बनं वा यथाभिमतध्यानाद्वा परमाणुपरं महत्त्वान्तोष्य वशीकारः क्षीणवृत्तेरभिजातस्येव मडेर ग्रहेत्रिग्रहणग्राह्येषु तत्स्थ तदञ्जनता समापत्तिः तत्र शब्दार्थज्ञानविकल्पैः संकीर्णा सवितर्का समापत्तिः स्मृतिपरिशुद्धौ स्वरूपशून्ये वार्थमात्रनिर्भासा निर्वितर्का एतयैव सविचारा निर्विचारा च सूक्ष्मविषया व्याख्याता सूक्ष्मविषयत्वं च अलिङ्गपर्यवसानम् ता एव सबीजः समाधिः निर्विचारवैसारद्ये ध्यात्मप्रसादः ऋतंभरा तत्र प्रज्ञा श्रुतानुमानप्रज्ञाभ्याम् अन्यविषयाविशेषार्थत्वात् तज्जः संसकारोऽन्यसंसकारप्रतिबन्धी तस्यापि निरोधे सर्वनिरोधान् निर्बीजः समाधिः इति समाधिपादः प्रथमः। अथ साधनपादद्वितीयः तपः स्वाध्यायेश्वरप्रणिधानानि क्रियायोगः समाधिभावनार्थः क्लेशतनुकरणार्थश्च अविद्यास्मितारागद्वेषाभिनिवेशाः क्लेशाः अविद्याक्षेत्रमुत्तरेषाम् प्रसुप्ततनुविच्छिन्नोदाराणाम् अनित्याशुचिदुःखानात्मसु नित्यशुचिसुखात्मख्यातिरविद्या दृग्दर्शनशक्त्योः एकात्मतेवास्मिता सुखानुशयी रागः दुःखानुशयी द्वेषः स्वरसवाही विदुषोऽपि तथा रूढोऽभिनिवेशः ते प्रतिप्रसवहेयाः सूक्ष्माः ध्यानहेयास्तद्वृत्तयः क्लेशमूलः कर्माशयो दृष्टादृष्टजन्मवेदनीयः सति मूले तद्विपाको जात्यायुर्भोगाः ते ह्लादपरितापफलाः पुण्यापुण्यहेतुत्वात् परिणामतापसंस्कारदुःखैर्गुणवृत्तिविरोधाच्च दुःखमेव सर्वं विवेकिनः हेयं दुःखम् अनागतम् दृष्टिदृश्ययोः संयोगो हेयहेतुः प्रकाशक्रियास्थिति शीलं भूतेन्द्रियात्मकम् भोगापवर्गार्थं दृश्यं विशेषाविशेषलिङ्गमात्रा लिङ्गानि गुणपर्वाणि द्रष्टादृशिमात्रः शुद्धोऽपि प्रत्ययानुपश्यः तदर्थ एव दृश्यस्य आत्मा कृतार्थं प्रति नष्टमप्यनष्टं तदन्यसाधारणत्वात् स्वस्वामी शक्त्योः स्वरूपोपलब्धिहेतुः संयोगः तस्य हेतुरविद्या तद्भावात् संयोगाभावो हानम् तदृशेः कैवल्यम्
विवेकख्यातिर्विप्लवाहानोपायः तस्य सप्तधा प्रान्तभूमौ प्रज्ञा योगाङ्गानुष्ठानाद् अशुद्धिक्षये ज्ञानदीप्तिराविवेकख्यातेः यमनियमासनप्राणायाम प्रत्याहारधारणाध्यानसमाधियो अष्टावङ्गानि अहिंसा सत्यास्तेय ब्रह्मचर्य अपरिग्रहायमाः जातिदेशकालसमया नवच्छिन्नाः सार्वभौमा महाव्रतम् शौचसन्तोषतपः स्वाध्यायेश्वरप्रणिधानानि नियमाः वितर्कबाधने प्रतिपक्षभावनम् वितर्काहिंसादयः कृतकारितानुमोदिता लोभक्रोधमोहपूर्वका मृदुमध्याधिमात्रा दुःखाज्ञानानन्तफला इति प्रतिपक्षभावनम् अहिंसा प्रतिष्ठायाम् तत्सन्निधौ वैरत्यागः सत्यप्रतिष्ठायाम् क्रियाफलाश्रयत्वम् अस्तेयप्रतिष्ठायाम् सर्वरत्नोपस्थानम् ब्रह्मचर्यप्रतिष्ठायाम् वीर्यलाभः अपग्रहस्थैर्ये जन्मकथन्ता सम्बोधः शौचात् स्वाङ्गुजुगुप्सा परैरसंसर्गः सत्त्वशुद्धि सौमनस्यैकाग्रेन्द्रिय जयात्मदर्शनयोग्यत्वानि च सन्तोषादनुत्तमः सुखलाभः कायेन्द्रिय सिद्धिरशुद्धिक्षया तपसः स्वाध्यायात् इष्टदेवता संप्रयोगः समाधिसिद्धिः ईश्वरप्रणिधानात् स्थिरसुखमासनम् प्रयत्नशैथिल्यानन्तसमापत्तिभ्याम् ततो द्वन्द्वानभिघातः तस्मिन् सति श्वासप्रश्वासयोः गतिविच्छेदः प्राणायामः स तु बाह्याभ्यन्तरस्तम्भ वृत्तिर्देशकालसङ्ख्याभिः परिदृष्टो दीर्घसूक्ष्मः बाह्याभ्यन्तरविषयाक्षेपि चतुर्थः ततः क्षीयते प्रकाशावरणम् धारणासु च योग्यता मनसः स्वविषया संप्रयोगे चित्तस्वरूपानुकार इवेन्द्रियाणाम् प्रत्याहारः ततः परमावस्यतेन्द्रियाणाम् इति साधनपादः द्वितीयः। अथ विभूतिपादः तृतीयः। देशबन्धश्चित्तस्य धारणा तत्र प्रत्यैकतानता ध्यानम् तदेवार्थमात्रनिर्भासम् स्वरूपशून्यमिव समाधिः त्रयमेकत्र संयमः तज्जयात् प्रज्ञालोकः तस्य भूमिशो विनियोगः त्रयमन्तरङ्गम् पूर्वेभ्यः तदपि बहिरङ्गम् निर्बीजस्य व्युत्थाननिरोधसंस्कारयोः अभिभप्तादुर्भावौ निरोधक्षणचित्तान्वयो निरोधपरिणामः तस्य प्रशान्तवाहिता संस्कारात् सर्वार्थैकाग्रतयोः क्षयोदयौ चित्तस्य समाधिपरिणामः ततः पुनः शान्तोदितौ तुल्यप्रत्ययौ चित्तस्यैकाग्रता परिणामः
एतेन भूतेन्द्रियेषु धर्मलक्षणावस्थापरिणामा व्याख्याताः। शान्तोदिताव्यपदेश्य धर्मानुपातिधर्मी क्रमान्यत्वं परिणामानत्वे हेतुः परिणामत्रयसंयमाद् अतीतानागतज्ञानम् शब्दार्थ प्रत्ययानामितरेतराध्यासात् संकरस्तत्प्रविभागात् संयमात् सर्वभूतऋतज्ञानम् संकरः संस्कारसाक्षात्करणात् पूर्वजातिज्ञानम् प्रत्ययस्य परचित्तज्ञानम् न च तत्सालम्बनं तस्य विषयीभूतत्वात् कायरूपसंयमात् ग्राह्यशक्तिस्तम्भे चक्षुः प्रकाशः संप्रयोगे अन्तर्धानम् एतेन शब्दाद्यन्तर्धानमुक्तम् सोपक्रमं निरुपक्रमं च कर्म तत्संयमाद् अपरान्तज्ञानमरिष्टेभ्यो वा मैत्र्यादिषु बलानि बलेषु हस्तिबलादीनि प्रवृत्त्यालोकन्यासात्मसूक्ष्मव्यवहितविप्रकृष्टज्ञानम् भुवनज्ञानं सूर्ये संयमात् चन्द्रे ताराव्यूहज्ञानम् ध्रुवे तद्गतिज्ञानम् नाभिचक्रे कायव्यूहज्ञानम् कण्ठकूपे क्षुत्पिपासानिवृत्तिः कूर्मनाड्यां स्थैर्यम् मूर्धज्योतिषी सिद्धदर्शनम् प्राधिभाद्वा सर्पम् हृदये चित्संवेत् सत्त्वपुरुषयोः अत्यन्तासङ्कीर्णयोः प्रत्ययाविशेषो भोगः परार्थत्वात् स्वार्थसंयमात् पुरुषज्ञानम् ततः प्रातिभश्रावणवेदनादर्शास्वादवार्ता जायन्ते ते समाधावुपसर्गाव्युत्थाने सिद्धयः बन्धकारणशैथिल्यात् प्रचारसंवेदनाच्च चित्तस्य परशरीरावेशः उदान जया जलपङ्ककण्टकादि स्वसङ्ग उत्क्रान्तिश्च समानजयाज्वलनम् श्रोत्राकाशयोः सम्बन्धसंयमाद्दिव्यं श्रोत्रम् कायाकाशयोः सम्बन्धसंयमाल्लघुतूलसमापत्तिश्च काशागमनम् बहिर्कल्पिता वृत्तिर्महाविदेहा ततः प्रकाशावरणक्षयः स्थूलस्वरूपसूक्ष्मान्वयार्थवत्त्व संयमाद्भूतजयः ततो अणिमादिप्रादुर्भावः कायसम्पत्तर्धमानविघातश्च रूपलावण्यबलवज्रसंहननत्वानि कायसम्पत् ग्रहणस्वरूपास्मितान्वयार्थवत्त्वसंयमाद् इन्द्रियजयः ततो मनोजवित्वं विकरणभावः प्रधानजयश्च सत्त्वपुरुषान्यताख्यातिमात्रस्य सर्वभावाधिष्ठातृत्वं सर्वज्ञातृत्वं च तद्वैराग्यादपि दोषबीजक्षये कैवल्यम् स्थान्युपनिमन्त्रणे सङ्गस्मयाकरणम् पुनः अनिष्टप्रसङ्गात् षडक्रमयोः संयमाद्विवेकजं ज्ञानम् जातिलक्षणदेशैः अन्यता नवच्छेदात् तुल्ययोस्तु
ततः प्रतिपत्तिः तारकं सर्वविषयं सर्वथा विषयं क्रमं चेति विवेकजं ज्ञानम् सत्त्वपुरुषयोः शुद्धिसाम्ये कैवल्यम् इति विभूतिपादः तृतीयः। अथ कैवल्यपादः चतुर्थः। जन्मौषधिमन्त्रतपः समाधिजाः सिद्धयः जात्यन्तरपरिणामः प्रकृत्या पुरात् निमित्तम् अप्रयोजकम् प्रकृतीनां वर्णभेदस्तु ततः क्षेत्रिकवत् निर्माणचित्तान्यास्मिता मात्रात् प्रवृत्तिभेदे प्रयोजकम् चित्तमेकमनेकेषां तत्र ध्यानजमनाशयम् कर्मा शुक्ला कृष्णम् योगिनस्त्रिविधमितरेषां ततस्तद्विपाकानुगुणानामेव अभिव्यक्तिर्वासनानां जातिदेशकालव्यभितानाम् अपि आनन्तर्यं स्मृतिसंस्कारयोः एकरूपत्वात् तासामनादित्वं चाशिषो नित्यत्वात् हेतुफलाश्रयालम्बनैः संगृहीत्वा देशामभावे तद्भावः अतीतानागतं स्वरूपतो स्त्यध्वभेदा धर्माणां ते व्यक्तसूक्ष्मा गुणात्मानः परिणामैकत्वाद् वस्तुतत्त्वं वस्तुसाम्ये चित्तभेदात् तयोः विभक्तः पन्थाः न चैक चित्ततन्त्रं चेदेवस्तु तत्प्रामाणकं तदा किं स्यात् तदुपरागापेक्षित्वाच्चित्तस्य वस्तु ज्ञाताज्ञातम् सदा ज्ञाताश्चित्तवृत्तयः तत्प्रभोः पुरुषस्यापरिणामित्वात् न तत्स्वभासं दृश्यत्वात् एकसमये चोभयानवधारणम् चित्तान्तरदृश्ये बुद्धिबुद्धेः अतिप्रसङ्गः स्मृतिसङ्करश्च चित्तेः अप्रतिसङ्क्रमायास्तदाकारापत्तौ स्वबुद्धिसंवेदनम् दृष्टिदृश्ययोः परक्तं चित्तं सर्वार्थं तदसङ्ख्येयवासनाभिः चित्रमपि परार्थं संहत्य कारिणत्वात् विशेषदर्शिन आत्मभावभावनानिवृत्तिः तदा विवेकनिम्नं कैवल्यप्रागभारं चित्तं तच्छिद्रेषु प्रत्यान्तराणि संस्कारेभ्यः हानमेषां क्लेशवदुक्तम् प्रसङ्ख्यानेऽप्यकुसीदस्य सर्वथा विवेकख्यातेः धर्ममेघः समाधिः ततः क्लेशकर्मनिवृत्तिः तदा सर्वावरणमलापेतस्य ज्ञानस्य नन्त्याजगेयमल्पम् ततः कृतार्थानां परिणामक्रम समाप्तिर्गुणानां क्षणप्रतियोगी परिणामपरान्तनिग्राह्यः क्रमः पुरुषार्थशून्यानां गुणानां प्रतिप्रशवः कैवल्यस्वरूपप्रतिष्ठा वा चितिशक्तिः इति कैवल्यपादः चतुर्थः। श्रीगुरुभ्यो नमः।
आबाहु पुरुषाकारम् सशङ्खचक्रासिधारिणम् सहस्रं शिरसं श्वेतं प्रणमामि पतञ्जलिम्। ॐ शान्तिः शान्तिः शान्तिः। ॐ मङ्गलम् ओङ्कारमङ्गलं गुरुमङ्गलं गुरुपादमङ्गलम्। ॐ मङ्गलम् ओङ्कारमङ्गलं गुरुमङ्गलं गुरुपादमङ्गलम्। ॐ मङ्गलम् ओङ्कारमङ्गलं गुरुमङ्गलं गुरुपादमङ्गलम्। Now I tell the other mantra, who I am. मैं कौन हूँ, who I am. ओम आनंदम ओम आनंदम ओम आनंदम ओम आनंदम। सद्गुरु शरणम सद्गुरु शरणम सद्गुरु शरणम सद्गुरु चरणम सद्गुरु चरणम सद्गुरु चरणम। ओम शक्ति ओम शक्ति ओम शक्ति ओम आदि शक्ति महाशक्ति पराशक्ति ओम। ओम शक्ति ओम शक्ति ओम शक्ति ओम आदि शक्ति महाशक्ति पराशक्ति ओम। ओम शक्ति ओम शक्ति ओम शक्ति ओम आदि शक्ति महाशक्ति पराशक्ति ओम। ओम शांति ओम शांति ओम शांति ओम शांति ओम। I am peaceful soul, I am peaceful, I am peaceful soul. Om Shanti Om, I am peaceful soul. Jai Gurudev.